दृष्टना युक्कारण दृष्टवटना दृष्टना तदिन्द्रन ज्योतिस्तुत इत्यनरैस्तुस्तनं प्रश्नः शैशोस्ते सुनिसिंगर विपाददो षष्ठा सैद्वेन्द्रगणनः सस्मिचदिस्मो पावसर्ते प्रतना प्रतीत विरस्तः गृहस्पदेः परिद्यारथन रक्षामिद्रापदधमनं प्रबन्धं सेना ब्रह्मणे युद्धजेन स्माकं विदरधनं बलविज्ञानस्मिरः प्रवीरः स सोनवादि सोमान उग्रः विवीरः विसुत्वः स चित्रचित्रमन्दिरतमास्तितगमितगत्रपितं गोविन्दं प्रजभाव जयन्तं प्रस्माममुणं तमाज सहस्रातां प्रियतं दविन्द्रं सकायानुसंरब्धोतं अभिगत्राणि साहसगामिनद्याविरसतमनिन्द्रः दुश्चवनः पृथुढयदस्माकं सेना आवतु प्रयस्मिन्द्रासन्नित बृहस्पति दक्षिणादिज्ञपुरयतु समः देवशरणमभिवन्दन्तिनां जयन्तिनां मरुद्धं सिद्धगोमं इन्द्रस्य कृष्णः वरुणस्य रागादित्यनं मरुतागशुद्धोग्रमः महामानं भुवनचभानं भोजदेवानं चेतमुदसातः उर्धस्य मगवन्नयुक्तः नित्यसत्त्वानं नामकानं मनाकुसिः उद्वृतनं बाजिनां नित्यतानं जयन्तजन्तुगुंसः अस्माकं विरह संवृत्तिसुतो तदेशस्माकं जायसवस्था जन्तुः अस्माकं विरह उत्तरे भवन्तु सौदेववतदेषु आमिषं चित्तप्रतिलभयन्ति गृहाणामुपरिय विप्रहि निर्दहृतशोकरिद्रामित्रः समासचिन्तनवान् अवसृष्टा परापदसरभ्यं ब्रह्मसंसितगच्छमित्रमः प्रबुद्धेषु मामिषं तज्जनिच्छसः प्रेतजयते हे नरो इन्द्रवसर्मच्छदुग्रावसन्तु बाहवे दृश्यः यथा असुतः अस्तायेनोषेणमलद्वपरेशमभित्यानम् अजनस्पृतमानहं तान् भवन्तुं तमासं कुम्प्रतेन हितानः अन्यान् न जानानः चन्द्रवाणसम्पदि कुमारभिषिकाय तन्नो